जय श्री कुल देवता। आज अमावस्या के पावन दिन हम प्रस्तुत कर रहे हैं श्री पितृदोष शांति स्तोत्रम। यह वह दिव्य स्तुति है जो हमारे दिवंगत पितरों को शांति प्रदान करती है और उनके आशीर्वाद से जीवन में उत्पन्न सभी बाधाओं को समाप्त करती है। मान्यता है कि इस शक्तिशाली स्तोत्र का 11 बार श्रवण करने से पितृदोष का प्रभाव शीघ्र शांत होता है, घर परिवार में सुख समृद्धि आती है और वंश में वृद्धि होती है। पितरों की कृपा पाने के लिए इस स्तोत्र को श्रद्धा पूर्वक सुने। श्री पितृदोष शांति स्तोत्रम। नमामि पितृदेवांश्च दिव्यरूपान् महाबलान्। पितृदोषकृतं दुःखं तच्छयं मे भवत्विह। त्वमेव जननी माता त्वमेव पितृपालकः। यत्कृतं दोषमज्ञानं क्षमस्व करुणाकर। सन्ततिं पातु पितरः कुलं पातु पितामहः। वंशवृद्धिकरं पुण्यं शान्तिं देहि निरन्तरं। पितॄणां ऋणमाख्यातं यत्कृते कर्म बन्धनात्। त्वत्कृपातो भवेत् मुक्तिः त्वं नमामि जनार्दन। ये च देवेषु तिष्ठन्ति ये च तिष्ठन्ति मानुषे सर्वेऽपि सुखिनो यान्तो मम दोषं निवारय। अन्नदानं च पिण्डं च श्राद्धं च पितृतर्पणं। यत्कृते विधिवत् कार्यं सफलं मे भवत्विह। आयुर्बलं यशो वीर्यं धनधान्यं तथा सुखं देहि मे कुलदेवेशाः पितृदोषं हरन्तु ते। इदं स्तोत्रं पठेन्नित्यं पितृदोषस्य शान्तये। तस्य वंशः सदा वृद्धिं पितृदेवाः प्रदास्यति। नमामि पितृदेवांश्च दिव्यरूपान् महाबलान्। पितृदोषकृतं दुःखं तच्छयं मे भवत्विह। त्वमेव जननी माता त्वमेव पितृपालकः। यत्कृतं दोषमज्ञानं क्षमस्व करुणाकर। सन्ततिं पातु पितरः कुलं पातु पितामहः। वंशवृद्धिकरं पुण्यं शान्तिं देहि निरन्तरं। पितॄणां ऋणमाख्यातं यत्कृते कर्म बन्धनात्। त्वत्कृपातो भवेत् मुक्तिः त्वं नमामि जनार्दन। ये च देवेषु तिष्ठन्ति ये च तिष्ठन्ति मानुषे सर्वेऽपि सुखिनो यान्तो मम दोषं निवारय। अन्नदानं च पिण्डं च श्राद्धं च पितृतर्पणं। यत्कृते विधिवत् कार्यं सफलं मे भवत्विह। आयुर्बलं यशो वीर्यं धनधान्यं तथा सुखं देहि मे कुलदेवेशाः पितृदोषं हरन्तु ते। इदं स्तोत्रं पठेन्नित्यं पितृदोषस्य शान्तये। तस्य वंशः सदा वृद्धिं पितृदेवाः प्रदास्यति। नमामि पितृदेवांश्च दिव्यरूपान् महाबलान्। पितृदोषकृतं दुःखं तच्छयं मे भवत्विह। त्वमेव जननी माता त्वमेव पितृपालकः। यत्कृतं दोषमज्ञानं क्षमस्व करुणाकर। सन्ततिं पातु पितरः कुलं पातु पितामहः। वंशवृद्धिकरं पुण्यं शान्तिं देहि निरन्तरं। पितॄणां ऋणमाख्यातं यत्कृते कर्म बन्धनात्। त्वत्कृपातो भवेत् मुक्तिः
त्वां नमामि जनार्दन। ये च देवेषु तिष्ठन्ति ये च तिष्ठन्ति मानुषे सर्वेऽपि सुखिनो यान्तो मम दोषं निवारय। अन्नदानं च पिण्डं च श्राद्धं च पितृतर्पणं यत्कृते विधिवत् कार्यं सफलं मे भवत्विह। आयुर्बलं यशो वीर्यं धनधान्यं तथा सुखं देहि मे कुलदेवेशाः पितृदोषं हरन्तु ते। इदं स्तोत्रं पठेन्नित्यं पितृदोषस्य शान्तये तस्य वंशः सदा वृद्धिं पितृदेवाः प्रदास्यति। नमामि पितृदेवांश्च दिव्यरूपान् महाबलान् पितृदोषकृतं दुःखं तच्छयं मे भवत्विह। त्वमेव जननी माता त्वमेव पितृपालकः यत्कृतं दोषमज्ञानं क्षमस्व करुणाकर। सन्ततिं पातु पितरः कुलं पातु पितामहः वंशवृद्धिकरं पुण्यं शान्तिं देहि निरन्तरं। पितॄणां ऋणमाख्यातं यत्कृते कर्म बन्धनात् त्वत्कृपातो भवेत् मुक्तिः त्वां नमामि जनार्दन। ये च देवेषु तिष्ठन्ति ये च तिष्ठन्ति मानुषे सर्वेऽपि सुखिनो यान्तो मम दोषं निवारय। अन्नदानं च पिण्डं च श्राद्धं च पितृतर्पणं यत्कृते विधिवत् कार्यं सफलं मे भवत्विह। आयुर्बलं यशो वीर्यं धनधान्यं तथा सुखं देहि मे कुलदेवेशाः पितृदोषं हरन्तु ते। इदं स्तोत्रं पठेन्नित्यं पितृदोषस्य शान्तये तस्य वंशः सदा वृद्धिं पितृदेवाः प्रदास्यति। नमामि पितृदेवांश्च दिव्यरूपान् महाबलान् पितृदोषकृतं दुःखं तच्छयं मे भवत्विह। त्वमेव जननी माता त्वमेव पितृपालकः यत्कृतं दोषमज्ञानं क्षमस्व करुणाकर। सन्ततिं पातु पितरः कुलं पातु पितामहः वंशवृद्धिकरं पुण्यं शान्तिं देहि निरन्तरं। पितॄणां ऋणमाख्यातं यत्कृते कर्म बन्धनात् त्वत्कृपातो भवेत् मुक्तिः त्वां नमामि जनार्दन। ये च देवेषु तिष्ठन्ति ये च तिष्ठन्ति मानुषे सर्वेऽपि सुखिनो यान्तो मम दोषं निवारय। अन्नदानं च पिण्डं च श्राद्धं च पितृतर्पणं यत्कृते विधिवत् कार्यं सफलं मे भवत्विह। आयुर्बलं यशो वीर्यं धनधान्यं तथा सुखं देहि मे कुलदेवेशाः पितृदोषं हरन्तु ते। इदं स्तोत्रं पठेन्नित्यं पितृदोषस्य शान्तये तस्य वंशः सदा वृद्धिं पितृदेवाः प्रदास्यति। नमामि पितृदेवांश्च दिव्यरूपान् महाबलान् पितृदोषकृतं दुःखं तच्छयं मे भवत्विह। त्वमेव जननी माता त्वमेव पितृपालकः यत्कृतं दोषमज्ञानं क्षमस्व करुणाकर। सन्ततिं पातु पितरः कुलं पातु पितामहः वंशवृद्धिकरं पुण्यं शान्तिं देहि निरन्तरं। पितॄणां ऋणमाख्यातं यत्कृते कर्म बन्धनात्
त्वत्कृपातो भवेत् मुक्तिः त्वां नमामि जनार्दन। ये च देवेषु तिष्ठन्ति ये च तिष्ठन्ति मानुषे सर्वेऽपि सुखिनो यान्तो मम दोषं निवारय। अन्नदानं च पिण्डं च श्राद्धं च पितृतर्पणं यत्कृते विधिवत् कार्यं सफलं मे भवत्विह। आयुर्बलं यशो वीर्यं धनधान्यं तथा सुखं देहि मे कुलदेवेशाः पितृदोषं हरन्तु ते। इदं स्तोत्रं पठेन्नित्यं पितृदोषस्य शान्तये तस्य वंशः सदा वृद्धिं पितृदेवाः प्रदास्यति। नमामि पितृदेवांश्च दिव्यरूपान् महाबलान् पितृदोषकृतं दुःखं तच्छयं मे भवत्विह। त्वमेव जननी माता त्वमेव पितृपालकः यत्कृतं दोषमज्ञानं क्षमस्व करुणाकर। सन्ततिं पातु पितरः कुलं पातु पितामहः वंशवृद्धिकरं पुण्यं शान्तिं देहि निरन्तरं। पितॄणां ऋणमाख्यातं यत्कृते कर्म बन्धनात् त्वत्कृपातो भवेत् मुक्तिः त्वां नमामि जनार्दन। ये च देवेषु तिष्ठन्ति ये च तिष्ठन्ति मानुषे सर्वेऽपि सुखिनो यान्तो मम दोषं निवारय। अन्नदानं च पिण्डं च श्राद्धं च पितृतर्पणं यत्कृते विधिवत् कार्यं सफलं मे भवत्विह। आयुर्बलं यशो वीर्यं धनधान्यं तथा सुखं देहि मे कुलदेवेशाः पितृदोषं हरन्तु ते। इदं स्तोत्रं पठेन्नित्यं पितृदोषस्य शान्तये तस्य वंशः सदा वृद्धिं पितृदेवाः प्रदास्यति। नमामि पितृदेवांश्च दिव्यरूपान् महाबलान् पितृदोषकृतं दुःखं तच्छयं मे भवत्विह। त्वमेव जननी माता त्वमेव पितृपालकः यत्कृतं दोषमज्ञानं क्षमस्व करुणाकर। सन्ततिं पातु पितरः कुलं पातु पितामहः वंशवृद्धिकरं पुण्यं शान्तिं देहि निरन्तरं। पितॄणां ऋणमाख्यातं यत्कृते कर्म बन्धनात् त्वत्कृपातो भवेत् मुक्तिः त्वां नमामि जनार्दन। ये च देवेषु तिष्ठन्ति ये च तिष्ठन्ति मानुषे सर्वेऽपि सुखिनो यान्तो मम दोषं निवारय। अन्नदानं च पिण्डं च श्राद्धं च पितृतर्पणं यत्कृते विधिवत् कार्यं सफलं मे भवत्विह। आयुर्बलं यशो वीर्यं धनधान्यं तथा सुखं देहि मे कुलदेवेशाः पितृदोषं हरन्तु ते। इदं स्तोत्रं पठेन्नित्यं पितृदोषस्य शान्तये तस्य वंशः सदा वृद्धिं पितृदेवाः प्रदास्यति। नमामि पितृदेवांश्च दिव्यरूपान् महाबलान् पितृदोषकृतं दुःखं तच्छयं मे भवत्विह। त्वमेव जननी माता त्वमेव पितृपालकः यत्कृतं दोषमज्ञानं क्षमस्व करुणाकर। सन्ततिं पातु पितरः कुलं पातु पितामहः वंशवृद्धिकरं पुण्यं शान्तिं देहि निरन्तरं। पितॄणां ऋणमाख्यातं
यत्कृते कर्म बन्धनात् त्वत्कृपातो भवेत् मुक्तिः त्वां नमामि जनार्दन। ये च देवेषु तिष्ठन्ति ये च तिष्ठन्ति मानुषे सर्वेऽपि सुखिनो यान्तो मम दोषं निवारय। अन्नदानं च पिण्डं च श्राद्धं च पितृतर्पणं यत्कृते विधिवत् कार्यं सफलं मे भवत्विह। आयुर्बलं यशो वीर्यं धनधान्यं तथा सुखं देहि मे कुलदेवेशाः पितृदोषं हरन्तु ते। इदं स्तोत्रं पठेन्नित्यं पितृदोषस्य शान्तये तस्य वंशः सदा वृद्धिं पितृदेवाः प्रदास्यति। नमामि पितृदेवांश्च दिव्यरूपान् महाबलान् पितृदोषकृतं दुःखं तच्छयं मे भवत्विह। त्वमेव जननी माता त्वमेव पितृपालकः यत्कृतं दोषमज्ञानं क्षमस्व करुणाकर। सन्ततिं पातु पितरः कुलं पातु पितामहः वंशवृद्धिकरं पुण्यं शान्तिं देहि निरन्तरं। पितॄणां ऋणमाख्यातं यत्कृते कर्म बन्धनात् त्वत्कृपातो भवेत् मुक्तिः त्वां नमामि जनार्दन। ये च देवेषु तिष्ठन्ति ये च तिष्ठन्ति मानुषे सर्वेऽपि सुखिनो यान्तो मम दोषं निवारय। अन्नदानं च पिण्डं च श्राद्धं च पितृतर्पणं यत्कृते विधिवत् कार्यं सफलं मे भवत्विह। आयुर्बलं यशो वीर्यं धनधान्यं तथा सुखं देहि मे कुलदेवेशाः पितृदोषं हरन्तु ते। इदं स्तोत्रं पठेन्नित्यं पितृदोषस्य शान्तये तस्य वंशः सदा वृद्धिं पितृदेवाः प्रदास्यति। नमामि पितृदेवांश्च दिव्यरूपान् महाबलान् पितृदोषकृतं दुःखं तच्छयं मे भवत्विह। त्वमेव जननी माता त्वमेव पितृपालकः यत्कृतं दोषमज्ञानं क्षमस्व करुणाकर। सन्ततिं पातु पितरः कुलं पातु पितामहः वंशवृद्धिकरं पुण्यं शान्तिं देहि निरन्तरं। पितॄणां ऋणमाख्यातं यत्कृते कर्म बन्धनात् त्वत्कृपातो भवेत् मुक्तिः त्वां नमामि जनार्दन। ये च देवेषु तिष्ठन्ति ये च तिष्ठन्ति मानुषे सर्वेऽपि सुखिनो यान्तो मम दोषं निवारय। अन्नदानं च पिण्डं च श्राद्धं च पितृतर्पणं यत्कृते विधिवत् कार्यं सफलं मे भवत्विह। आयुर्बलं यशो वीर्यं धनधान्यं तथा सुखं देहि मे कुलदेवेशाः पितृदोषं हरन्तु ते। इदं स्तोत्रं पठेन्नित्यं पितृदोषस्य शान्तये तस्य वंशः सदा वृद्धिं पितृदेवाः प्रदास्यति। श्रीपितृदोषशान्तिस्तोत्रं श्रीपितृदेवार्पणमस्तु।